ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र परिभाषाप्रकरणे वयं भवामः। परिभाषाप्रकरणस्यास्य मिदजोन्त्यात् परः इति काचित् परिभाषा अस्माभिः पठ्यमाना वर्तते। गतपाठः पञ्चमः पाठः प्रवृत्तः। तस्मिन् पाठे मिदजोन्त्यात् परः इति अस्याः परिभाषायाः तत्र अस्माभिः अस्य परिभाषासूत्रस्य पदच्छेदः, तत्र कस्य पदस्य अनुवर्तनं भवति, अपि च पदगतसमस्तपदानां विग्रहः, अचः इत्यत्र निर्धारणषष्ठी भवति इति विषयः पठितः। ततश्च उदाहरणानि कानिचन दृष्टानि, यथा वारीणि, अपि च भिनत्ति, मुञ्चति इत्यादीनि द्वित्राणि उदाहरणानि दृष्टानि। तत्र विचारः प्रचलति यत् अन्तावयवः इति सूत्रार्थः कुतः क्रियते इति चेत् तत्र उच्यते, नाम आद्यन्तौ टकितौ इत्यत्र पठितं यत् पदम् आद्यन्तौ इति, तस्मात् पदात् अन्त इति शब्दस्य अनुवर्तनं मिदचोन्त्यात् परः इत्यत्र भवति। अर्थात् तत्र अन्त इति एकदेशः यः वर्तते आद्यन्तौ इत्यस्य, तस्य अनुवर्तनम् अत्र भवति। कुतः? स्वरितत्वात्। नाम तत्र एतत् प्रतिज्ञाबलेन तज्ज्ञायते यत् तत्र अन्तशब्दस्य स्वरितत्वं वर्तते। अतः तस्य अन्तशब्दस्य एव अत्र अनुवर्तनं भवति, आदि इत्यस्य अनुवर्तनं तु न भवति। यदि कोऽपि तत्र आदिशब्दः, आद्यन्तौ इत्यत्र आदिशब्दः स्वरितः वर्तते इति कथयति, अतः तस्य अनुवर्तनमत्र भवतु इति यदि कथयति, तर्हि तु अनिष्टता भविष्यति। कुतः? तर्हि सूत्रार्थः कथं भविष्यति? अचां मध्ये यो अन्त्यः तस्मात् परः तस्य एव आद्यवयवः मित् स्यात् इत्येवं रीत्या सूत्रार्थः भविष्यति। तथा यदि सूत्रार्थः, तर्हि तु तत्र अनिष्टः प्रयोगः भविष्यति। इदानीं यथा अस्माभिः पूर्वस्मिन् पाठे तत्र उदाहरणं दृष्टमेव। वारीणि इति, तत्र वारी इति शब्दात् जस् इति प्रत्ययः विधीयते। तस्मिन् जसि प्रत्यये तस्य स्थाने इ इति भवति, नुमागमः भवति। केन? इकोचि विभक्तौ इत्यनेन सूत्रेण नुमागमः भवति। वारी न इ, वारी न इ इत्यवस्थायां सर्वनामस्थाने चासम्बुद्धौ इत्यनेन सूत्रेण किम् उच्यते तत् पश्यन्तु। तदस्माभिः अग्रिमे पाठे विचारणीयमासीत् इति एतावत् पर्यन्तं गतपाठे उक्तम् आसीत्। एवञ्च पञ्चमः पाठः यः प्रवृत्तः तस्मिन् इदं पठितम्। इदानीं च षष्ठे अस्मिन् पाठे सर्वनामस्थाने चासम्बुद्धौ इत्यस्य कथं प्रवृत्तिः इति चेत्, तत्र सर्वनामस्थाने चासम्बुद्धौ इति सूत्रं कथयति किम् इति पश्यन्तु। अपि च अस्माकं या स्थितिः वर्तते तां स्थितिमपि बुद्धौ स्थापयन्तु। अस्माकं स्थितिः वर्तते वारिन् इ,
सर्वनामस्थाने च सम्बुद्धौ कथयति सर्वनामस्थाने च परतः। अत्र परतः यः इ अस्ति खलु तस्य सर्वनामस्थानसंज्ञा वर्तते। सर्वनामस्थानम् इति एकं सूत्रं, तेन सूत्रेण सर्वनामस्थानसंज्ञा वर्तते। तर्हि सर्वनामस्थाने परतः असम्बुद्धौ नाम सम्बुद्धिभिन्नः सः सर्वनामस्थानसंज्ञकः स्यात्। सम्बुद्धिः का भवति, सम्बुद्धिभिन्नः कः भवति इति सर्वम् अग्रे ज्ञास्यते, अधुना अपेक्षितमिति नास्ति। नोपधायाः दीर्घः भवति नाम नकारान्तस्य उपधायाः दीर्घः भवति। अत्र नुं विधानं कृत्वा वारिन् इति नकारान्तता लब्धा वर्तते शब्दस्य। तर्हि नकारान्तस्य वारिन् इति शब्दस्य उपधावर्णः कः वर्तते? तस्य उपधावर्णः वर्तते इ इति। तस्य इ इत्यस्य दीर्घः भवति इत्युच्यते सर्वनामस्थाने च सम्बुद्धौ इत्यनेन। अतः तस्य दीर्घः भवति वारी न इ, वारीनि इति। ततः अणत्वं भवति वारीणि इत्यस्य प्रयोगस्य सिद्धिः भवति। तर्हि वारीणि इत्यत्र अस्माभिः दृष्टं यदा एषः नुम् अचां मध्ये यः अन्त्यः अस्ति वारि इत्यत्र इ, तस्य अन्तावयवत्वेन यदा अस्माभिः विहितः तदैव तत्र अणत्वादिकं सम्पन्नं, तदैव तत्र दीर्घः अपि सम्पन्नः, वारीणि इति रूपं सिद्धं। यदि तु नाम आद्यन्तौ टकितौ इत्यस्मात् आदिः इत्यस्य अनुवर्तनं स्वीकुर्मः तर्हि सूत्रार्थः भविष्यति अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः मित् स्यात् इति। एवं रीत्या सूत्रार्थः न भविष्यति, परन्तु अचां मध्ये यः अन्त्यः तस्मात् परः तस्य आद्यवयवः मित् स्यात् इति भविष्यति। तर्हि तु वारि इत्यत्र रेफात् परः यः इ वर्णः वर्तते तस्मात् तस्य आदौ आगत्य नाम तस्मात् पूर्वमेव आगत्य तस्य अवयवभूतः सः नुं स्थास्यति। यथा टितः तिष्ठन्ति भविता इत्यादिषु अस्माभिः यथा दृष्टं तथा चेत् वार्न वार्न इ एवं भविष्यति। तदा वार्न इ अनयोः सवर्णदीर्घः भविष्यति। वार्णी अणत्वं वार्णी इति अनिष्टः प्रयोगः सेत्स्यति। अतः वार्णी इत्यादयः अनिष्टाः प्रयोगाः न स्युः। सर्वनामस्थानस्य च सम्बुद्धौ इत्यादि सूत्रेभ्यः अवसरः लभ्येत। अन्यथा नुं यदि एवं रीत्या न स्थास्यति तर्हि सर्वनामस्थाने च सम्बुद्धौ इत्यादिभिः सूत्रैः कथम् अत्र दीर्घः कर्तुं शक्येत? तर्हि राजन् इत्यादिषु एव प्रवृत्तिः भविष्यति, अत्र प्रवृत्तिः न भविष्यति। एवं खलु? अतः आदि इत्यस्य अनुवर्तनम् अत्र स्वीकर्तुं न शक्यते, तत्र इदं कारणं भवति। अतः कथयति अग्रे, तदेव पुनः पश्यन्तु तां पङ्क्तिम्। आदिग्रहणम् अनुवर्त्य परादित्व अभ्युपगमे तु नाम आदिशब्दस्य अनुवर्तनं कृत्वा आद्यवयवस्य नाम अचां मध्ये यः अन्त्यः तस्य एव तस्मात् परः नाम तर्हि परः इति न भविष्यति, परन्तु आदिग्रहणमनुवृत्य परादित्व अभ्युपगमेतु नाम तस्य वर्णस्य सः आदित्वेन स्थास्यति। नाम अचां मध्ये यः अन्त्यः वर्तते तस्य अन्त्यस्य आदित्वेन आगत्य स्थास्यति। कथयति परादित्वाभ्युपगमेतु नाम पूर्वं तु उक्तं किं नाम तस्य परः एव अवयवः भवति इति, तस्मात् परः आगत्य तस्य एव अवयवः भवति इति खलु उक्तम्। तर्हि तत्र
कथयति वारीणि वारीणि इति बहुवचने सर्वनामस्थाने च सम्बुद्धौ इति नान्तस्य किं नान्ताङ्गस्य विहितः दीर्घः न सिद्ध्येत् इति। नाम तस्य नान्तत्वमेव न सेत्स्यति। कुतः? यतः तस्य नकारान्तत्वमेव न लप्स्यते। कुतः? यतः अपेक्षिते स्थले नुं नागमिष्यति। नुं तु अनपेक्षिते स्थले आगमिष्यति न वा? नाम अत्र पङ्क्तौ उक्तं खलु परादित्व अभ्युपगमे, परादित्वाभ्युपगमे इति खलु उक्तं। नाम यदि तत्र अस्य अभिप्रायः एषः, यदि अन्तावयवः भवति तर्हि तु यः अन्त्यः वर्तते तस्मात् आगत्य तस्मात् परः तस्य अन्तावयवः तिष्ठति इति अर्थः कथं लभ्यते? अन्तशब्दात् लभ्यते। यदि आदिग्रहणं कृतं तर्हि तस्य आदित्वेन आगत्य तिष्ठति, नाम तस्य आद्यवयवत्वेन आगत्य तिष्ठति। एतादृशे अभ्युपगमे, नाम एतादृशे अवगमे जाते तु सः नुं यत्र अपेक्षिते स्थले अपेक्षितः तत्र सः न स्थास्यति, परन्तु अन्यत्र स्थास्यति यत्र तस्य अपेक्षा नास्ति। तेन अस्य नान्तता न लप्स्यते। वारिन् इत्यस्य नान्तता न लप्स्यते यदि, तर्हि सर्वनामस्थाने च सम्बुद्धौ इत्यस्य प्रवृत्तिः अपि न भविष्यति। अतः आदिग्रहणस्य अनुवर्तनम् अत्र कर्तुं न शक्यते इति अत्र अर्थः अस्याः पङ्क्तेः भवति। समीचीनं। ततः परम् अग्रे पश्यन्तु। एवञ्च अयम् अभिप्रायः अस्याः पङ्क्तेः भवति। इदानीम् अग्रे कश्चन विषयः इतोपि विशिष्टः उच्यमानः वर्तते। पङ्क्तिं पठामि आदौ, तदनन्तरं समन्वयनं करिष्यामि। अभक्तत्वे तु वहन् लिहः इत्यत्र वहाभ्रे लिहः इति खशि अरुर्द्विषदजन्तस्य मुम् इति मुमि तस्य मोनुस्वारः इति मान्तस्य पदस्य विहितः अनुस्वारः न स्यात् इति अत्र अस्ति कश्चन विचारः। इदानीं समीचीनम्। एकः प्रयोगः अस्ति आदौ, वहन् लिहः इति प्रयोगः अस्माभिः साधनीयः। वहन् लेढि इति वहन् लिहः, लेढि इति तत्र लट्लकारे प्रथमपुरुषे एकवचने क्रियापदं भवति। किं? लेढि, लिह आस्वादने। वहन् लिढ, तत्र वहन् लेढि वहन् लिहः इति तत्र प्रयोगः भवति। अत्र वह इत्यस्य शब्दस्य अर्थः अस्माभिः ज्ञातुं शक्यते। वृषस्कन्धप्रदेशः इति तत्र उच्यते। नाम वृषः यः भवति अथवा वृषभः यः भवति तस्य स्कन्धप्रदेशस्यापि इदं नाम भवति। तर्हि वहन् लिहः कः इति चेत् यः वहन् लेढि, नाम वहः यः वर्तते तस्य तदेव लेहनं यः करोति, जिह्वया यः लेहनं करोति सः वहन् लिहः भवति। तत्र कस्मैचित् प्राण्यन्तराय अपि वहन् लिहः इति प्रयोगः व्यवहृतः स्यात्। तदर्थम् अस्माभिः कोशः द्रष्टव्यः। भवतु, वयं तु आदौ अत्र वहन् लिहः इति प्रयोगं साधयामः। ततः परम् अत्र या पङ्क्तिः व्याख्यात्रा आरब्धा वर्तते तस्याः पङ्क्तेः समन्वयनं कुर्मः। तर्हि वहन् लेढि इति विग्रहः भवति। तत्र वह अम् इति एवं रीत्या उपपदे सति लिह धातोः तत्र खश् प्रत्ययः भवति। कः प्रत्ययः? खश्। केन सूत्रेण? वहाभ्रे लिहः इत्यनेन सूत्रेण। खशः अ अवशिष्यते। का स्थितिः जायते? वह अम् लिह अ
खशः अ इति अवशिष्यते इति उक्तमेव। अतः वः लिह अ, वः लिह इति स्थितिः जायते। उपपदसमासः भवति अत्र। अं यः आगतः तस्य लोपः भवति। अतः वः लिह इति स्थितिः लभ्यते। वः लिह इत्यवस्थायाम् एकं सूत्रं भवति। अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण मुमागमः क्रियते। कस्य? वः इत्यस्य। मुम् अस्ति मित्। कुतः? यतः तस्मिन् मकारः इति संज्ञकः वर्तते। उकारः उच्चारणार्थः। म इत्येव केवलम् अवशिष्यते। अतः का स्थितिः जायते? वः म लिह। अत्र यः म अस्ति तस्य म इत्यस्य अनुस्वारः भवति। केन? मोनुस्वारः इत्यनेन। अतः वः म वः अनुस्वारः लिह आहत्य वहं लिह इति सिद्धः भवति शब्दः। तस्मात् सुप्रत्ययः भवति। सस्य ऋत्वे विसर्गे सति वहं लिहः इति प्रयोगः सिद्ध्यति। वहं लिहः इत्यस्य रूपसिद्धिं वयं ज्ञातवन्तः। सामान्येन ज्ञातवन्तः, विशेषेण तु अग्रिमेषु प्रकरणेषु ज्ञास्यामः इति अस्माकं स्पष्टता अस्ति एव। तत्रैव अस्माकं स्पष्टता भविष्यति एव। इदानीम् अत्र पङ्क्तौ अनुस्मरामः। पङ्क्तिः अस्ति, किं कथयति? आदिग्रहणं क्षन्तव्यः। पङ्क्तिः इतः अभक्तत्वे तु वहं लिह इत्यत्र वहाभ्रे लिहः इति खशि अरुर्द्विषदजन्तस्य मुम् इति मुमि तस्य मोनुस्वारः इति मान्तस्य पदस्य विहितः अनुस्वारः न स्यात् इति। अत्र अभक्तत्वे तु इत्यस्य अर्थः अस्माभिः ज्ञातव्यः वर्तते। अन्या पङ्क्तिः तु स्वयमेव स्पष्टा भविष्यति। अन्यत् पङ्क्तौ वहन् लिह इत्यस्य रूपसिद्धिः उक्ता अस्ति, तावदेव। पश्यन्तु, अस्माभिः वहाभ्रे लिहः इत्यनेन खश् इति प्रत्ययः कृतः खलु। अपि च अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः कृतः मध्ये खलु। भवद्भिः सर्वापि रूपसिद्धिः लिखिता स्यात्। अतः अस्याः पङ्क्तेः अवगमनाय स्पष्टता न भविष्यति, क्लेशः न भविष्यति। मोनुस्वारः इत्यनेन मकारस्य अनुस्वारः कृतः एव खलु। समीचीनं। मोनुस्वारः इत्यस्य अर्थः ज्ञातव्यः। नाम किम् उच्यते मोनुस्वारः इत्यनेन? मान्तस्य पदस्य अनुस्वारः स्यात् हलि। तर्हि मुमागमानन्तरं वहम् इति खलु स्थितिः जायते। तर्हि वह इति यः पूर्वं शब्दः अकारान्तः आसीत् तस्य इदानीं मकारान्तता सम्पन्ना मुमागमानन्तरं। मुम् कीदृशः वर्तते? मुम् अत्र मित् वर्तते। एवं खलु। अतः मकारान्तता सम्पन्ना। मकारान्तता सम्पन्ना इति कृत्वा इदानीं मान्तं पदमिदं सिद्धं। किं? वहम् इति। अतः मान्तस्य पदस्य अनुस्वारः स्यात् हलि परतः। लिह इत्यस्य ल इति हल् रूपः परतः अस्ति एव। अतः अनुस्वारः भवति वहं लिहः इति प्रयोगः सिद्ध्यति। इदं कदा सम्पन्नं? नाम मोनुस्वारः इत्यस्य प्रवृत्तिः अत्र कथं सम्भवा इति चेत्, यदा एषः मित् अत्र यः विहितः मुम् इति, सः मुम् मित् यदा यस्य विहितः तस्य एव अवयवभूतः सञ्जातः। एवं खलु। यदि तस्मात् पृथक् सः स्यात् तर्हि वः इत्यस्य मान्तपदत्वं न लभ्येत। पदत्वमपि कथम् इत्यपि भवन्तः चिन्तयन्तः भवेयुः। अतः एव तत्र लौकिकविग्रहवेलायां किम् आगतं, किम् अस्माभिः का स्थितिः स्थापिता आसीत्? वः अं लिह खश् इति स्थितिः स्थापिता आसीत्। तस्य समासः उपपदसमासः प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञत्वात् सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् भवति। नाम तत्र अं यः भवति तेन तस्य लुक् भवति। नाम सः अं तत्र न दृश्यते।
प्रत्ययलोपे प्रत्ययलक्षणम् इति अग्रे काचित् विशिष्टा व्यवस्था पठिष्यते। तां विशिष्टां व्यवस्थाम् आश्रित्य अत्र यः म इति अस्ति खलु, नाम अत्र अम् इति यः प्रत्ययः लुप्तः खलु, सः तत्र तिष्ठति, नाम तस्य लक्षणं तत्र तिष्ठति। सः लुप्तः भवतु नाम, परन्तु तस्य तत्र अदृश्यरूपेण स्थितिः भवति, अतः वः इत्यस्य पदत्वं भवति। इदानीं ततः मुमागमः कृतः वः लिह इत्यवस्थायां। तर्हि मुमागमानन्तरं तत्र मुं सहितः वः इति एतावान् समुदायः यः वर्तते तस्य पदसंज्ञा भवति। अतः पदस्य अन्ते म इति लभ्यते। पदस्य अन्ते म इति लभ्यते इति कृत्वा एव तत्र मोनुस्वारः इत्यस्य सूत्रस्य प्रवृत्तिः भवति। अन्यथा मोनुस्वारः इत्यस्य प्रवृत्तिः न भवितुम् अर्हति। चिन्तयन्तु, यदि एषः मुं वः इत्यस्य अवयवः न भवेत्, नाम वः इत्यस्य एव एकः भागः न भवेत्। वः इति किम् अस्ति? वः इति एकं पदम् अस्ति। अतः तस्य पदस्य यदि एषः मुं तस्य एव अवयवः न स्यात्, तर्हि वः इत्यस्य मकारान्तता लभ्येत वा? न लभ्येत। तर्हि मुमः पृथगेव स्वकीयम् अस्तित्वं भवेत्। पृथगेव यदि मुमः अस्तित्वं स्यात् तर्हि मुं तु न किमपि पदं। मुं किमपि पदं नास्ति यदि, तर्हि तस्य मोनुस्वारः इति अनुस्वारमपि कर्तुं न शक्नोति। कुतः? यथा मोनुस्वारः इति किं कथयति? मान्तस्य पदस्य अनुस्वारः स्यात् इति मोनुस्वारः इत्यनेन उच्यते, वा न वा? तर्हि मान्तस्य पदस्य अनुस्वारः न स्यात्, परन्तु मान्तस्य पदस्य अनुस्वारः सम्भवति कदा? यदि अत्र एषः मुं यस्य उक्तः, कस्य उक्तः? वः इत्यस्य उक्तः, तस्य एव अवयवः भवति इति। अतः वः इत्यस्य एव अवयवः भवति, नाम तस्य एव एकम् अङ्गम् इदं भवति। अतः मुं सहितस्य तत्र पदान्तत्वम् अवगम्यते। अतः मुं सहितस्य वः इत्यस्य पदान्तत्वं भवति यदा वहम् इत्यस्य, तदनन्तरं तत्र मोनुस्वारः इत्यस्य प्रवृत्त्या वहं लिहः इति प्रयोगः सिद्धः भवति। समीचीनम्। एवञ्च वयं पश्यामः यत् वहं लिहः इति प्रयोगः एवं सिद्ध्यति, परन्तु अत्र अवधातव्यः अंशः कः? नाम यः मुं विहितः सः मुं तस्य भक्तः एव भवतु, अभक्तः न भवतु। उक्तं खलु, इदानीं पङ्क्तौ आगच्छन्तु। अभक्तत्वे तु नाम न भक्तत्वं यदि भवति, भक्तत्वं यदि न भवति, कस्य? तस्य मितः। मित् कः अस्ति अत्र? नुम्। अभक्तत्वे तु नाम भक्तः नाम अवयवः। भक्तशब्देन अत्र किं ग्राह्यम्? अवयवः। न भक्तः अभक्तः नाम अनवयवः। नाम यदि यस्य उक्तः तस्य एव एषः मित् मुम् इत्यादिः यदि तस्य अवयवः न स्यात् तर्हि नाम वहन् लिहः इत्यादिषु मोनुस्वारः इत्यनेन अनुस्वारः भवितुं नार्हति। ज्ञायते वा न वा? यदि अनुस्वारः न स्यात् तर्हि वहमलिहः इति अनिष्टः प्रयोगः स्यात्। अतः उक्तं, पश्यन्तु इदानीं पङ्क्तिं पश्यन्तु। अभक्तत्वे तु वहन्लिहः इत्यत्र वहाभ्रे लिहः इति खसि अरुर्द्विषदजन्तस्य मुम् इति मुमि तस्य मोनुस्वारः इति मान्तस्य पदस्य विहितः अनुस्वारः न स्यात् इति। मान्तस्य पदस्य इत्यनेन विहितः अनुस्वारः एव न स्यात् इति तत्र अर्थः उच्यते। समीचीनम्। अग्रे कथ्यते। तर्हि एषा पङ्क्तिः मन्ये स्पष्टा स्यात्। अभिप्रायः एषः अत्र उक्तः, नाम यः मित् यस्य उच्यते तस्य एव अवयवः भवति इति। अतः एव सूत्रार्थकरणसमये किम् उक्तम्? अचां मध्ये यो अन्त्यः तस्मात् परः तस्य अन्तावयवः इत्युच्यते। अतः वहन् लिहः इत्यादिषु
मोनुस्वारः इत्यादीनां प्रवृत्तिः सुकरा भवति। यदि तु तस्य एव अवयवः न स्यात्, तस्य अभक्तत्वं तस्य स्यात् यदि, तर्हि तु वहन् लिहः इत्यादिषु अनुस्वारस्य प्रवृत्तिः एव न स्यात् इति उक्तम्। समीचीनम्। अस्तु, अग्रे कथयति। वस्तुतस्तु इत्यतः पश्यन्तु। वस्तुतस्तु यस्य समुदायस्य मिद्विहितः, एवं खलु, यस्य समुदायस्य मित् नाम यः कोऽपि मित्, सः श्नं वा, सः नुं वा, सः मुं वा, यः कोऽपि, तर्हि यस्य समुदायस्य मिद्विहितः तस्य अचां मध्ये यः अन्त्यः तस्मात् परः तस्य समुदायस्य अन्तावयवः इति व्याख्येयम् इति। दीक्षितेन सूत्रार्थः कथं कृतः? अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः। तर्हि एतेन तस्य समग्रस्य समुदायस्य अन्तावयवः इति अर्थः न लभ्यते, परन्तु यस्य सः विहितः तस्य एव अवयवः भवति। एवं खलु? तर्हि तत्र नाम इदानीं यथा अस्माभिः प्राक्तनप्रयोगेषु दृष्टं, रुदादिभ्यः श्नम् अथवा तत्र शेमुचादीनां तत्र अन्त्यः तत्र मिदचोन्त्यात् परः एतावत् पर्यन्तं मूले यः सूत्रार्थः दृष्टः तत्सूत्रानुसारं तु एवम् अर्थः ज्ञायते यत् अन्त्यः अच् वर्तते अचां मध्ये, तस्य एव परः तस्य एव अवयवः भवति, न तु समग्रस्य समुदायस्य भवति इति। समग्रस्य समुदायस्य एव अवयवः सः भवतु इति वस्तुतः अर्थः कर्तव्यः। यथा वः इत्यत्रापि यद्यपि सत्यं हकारोत्तरवर्ती यः अकारः तस्य अन्तावयवः तस्मात् परः आगत्य तिष्ठति इति न वक्तव्यं, परन्तु समग्रस्य एव समुदायस्य सः मुं भवतु इति वक्तव्यम्। पुनः पङ्क्तिं पश्यन्तु। वस्तुतस्तु यस्य समुदायस्य मिद्विहितः तस्य अचां मध्ये यः अन्त्यः तस्मात् परः तस्य समुदायस्य अन्तावयवः, यस्य समुदायस्य विहितः तत्र ये अचः वर्तन्ते तेषु अपि अच् वर्णेषु यः अन्त्यः तस्मात् परः तस्य अचः अन्तावयवः न, परन्तु तस्य समग्रस्य समुदायस्य अन्तावयवः, समुदायस्य अन्तावयवः सः मित् भवति इत्येवं रीत्या व्याख्येयम्। तेन वहन् लिहः इत्यादिषु प्रयोगेषु इतोपि स्पष्टता भवति इत्यर्थः। यद्यपि दीक्षितेन यः सूत्रार्थः उक्तः तत्सूत्रार्थानुसारमपि तत्र निर्वाहः भवति, परन्तु भाष्ये एवम् इष्टं वर्तते, नाम भाष्यस्य नाम समग्रस्य समुदायस्य एव अन्तावयवता तत्र वक्तव्या इति भाष्ये उक्तं वर्तते। अतः अग्रे कथयति। किं कथयति पश्यन्तु। अतः एव समुदायभक्तः मित्, भक्तः तत्र अवयवः इत्यर्थः, नाम समुदायस्य अवयवः मित् इति भाष्यं सङ्गच्छते, नाम अतः एव भाष्यस्य सङ्गतिः भवति इति। समासाश्रयविधौ मूलकारश्च वक्ष्यति। किं वक्ष्यति? अङ्गस्य नुं विधानात् तद्भक्तो हि नुम् इति। नाम समासाश्रयविधौ, समासाश्रयविधिप्रकरणे अग्रे समासप्रकरणे समासस्यापि अवान्तरप्रकरणम् अन्तिमं भवति समासाश्रयविधिप्रकरणं, तत्र कथयिष्यति। तत्र एकं सूत्रम् अस्ति प्रातिपदिकान्तनुं विभक्तिषु। तस्मिन् सूत्रे तत्सूत्रव्याख्यानवेलायां कथयिष्यति अङ्गस्य नुं विधानात् तद्भक्तो हि नुं, नाम नुम् अङ्गस्य विहितः इति कृत्वा तद्भक्तः नाम तस्य अवयवः, अङ्गं किम्? अङ्गम् एकः शब्दसमुदायः एकः समुदायः वर्तते, वर्णसमुदायविशेषः वर्तते। अतः तद्भक्तः नाम तस्य अवयवः भवति कः? नुम् इति। एतं विषयम् इतोपि स्पष्टीकृत्य समासाश्रयविधिप्रकरणे मूलकारः नाम एतद्ग्रन्थमूलकारः नाम भट्टोजिदीक्षितः सिद्धान्तकौमुदीकारः तत्र कथयिष्यति स्वयमेव इत्यर्थः। एवञ्च मिदचोन्त्यात् परः इति परिभाषायाः तत्र विशिष्टः विचारः कश्चन अस्माभिः अत्र कृतः।
एतं विचारं वयं बुद्धौ दृढं स्थापयेम। कुतः इति चेत् येषां विचाराणाम् अग्रे असकृत् अपेक्षा अस्ति। असकृत् नाम वारं वारम् अपेक्षा वर्तते। अस्माभिः तत्र तत्र प्रकरणेषु एतेषाम् अपेक्षायाः अनुभवः करिष्यते। एवञ्च मिदचोन्त्यात् परः इति सूत्रम् अत्रैव सूत्रस्थः विचारः बालमनोरमानुसारेण अत्रैव समाप्तिं गच्छति। एतावत् अपि यदि भवद्भिः दृढतया बुद्धौ स्थाप्यते तर्हि महत् किमपि सिद्धम् इत्येव अहं वदामि। यद्यपि अन्ये प्रौढेषु ग्रन्थेषु प्रौढासु व्याख्यासु इतोपि अधिकाः विचाराः कृताः भवन्ति, परन्तु सद्यः ते विचाराः अनपेक्षिताः। भवन्तः एकवारं यदि बालमनोरमामादाय कौमुद्याः मूलं समग्रमपि स्पष्टीकरिष्यन्ति तर्हि प्रौढग्रन्थान् तु भवन्तः लीलया एव नाम अनायासेन एव स्वयमेव स्वाध्यायबलेन एव अवगन्तुं समर्थाः भविष्यन्ति। कुतः? यत् प्रौढग्रन्थानाम् अयम् आधारः नव्यक्रमे, प्राचीनक्रमे तु काशिका। तर्हि यदि आधारः दृढः अस्ति तर्हि अग्रे तु निश्चयेन तत्र क्लेशः एव न भवति। समग्रम् अपि भवनं स्थितं भवति। व्याकरणभवनं यदि निर्मितं स्थितं चास्ति तर्हि समग्रम् अपि वेदवाङ्मयं सुस्थिरं भवति इत्यत्र नास्ति संशयः। भवतु। एवञ्च विशिष्टा काचित् परिभाषा अस्माभिः एतावता पठिता, विशिष्टा च परिभाषा इदानीम् अस्माभिः अग्रे पठिष्यते। तत्र अष्टाध्याय्यामपि परिभाषाप्रकरणम् अस्ति। पश्यन्तु, अष्टाध्याय्यां परिभाषाप्रकरणम् इतः आरभ्यते। आद्यन्तौ टकितौ मिदचोन्त्यात् परः ये च इघ्रस्वादेशे षष्ठीस्थाने योगास्थानेन्तरतमः उरण्रपरः अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य इति। परन्तु इतः बहिः अपि नाम एतानि यानि सूत्राणि मया पठितानि प्रथमाध्यायस्य प्रथमे पादे, ततः बहिः अपि परिभाषासूत्राणि वर्तन्ते। यथा इको गुणवृद्धि तत् आरम्भे अस्ति तृतीयं सूत्रम्, अचश्च तत्तु अनन्तरं वर्तते। अतः तत्र तत्रापि परिभाषाः अपेक्षानुसारं पठिताः वर्तन्ते। भवतु। अतः वयम् इदानीम् अग्रिमं सूत्रं पठामः। परिभाषासूत्रम् अतीव मुख्यं सूत्रं भवति तदपि, यद्यपि सर्वाणि अपि इमानि मुख्यानि एव, परन्तु तदपि। सूत्रं भवति षष्ठीस्थाने योगा इति। तत्र षष्ठीस्थाने योगा इत्यस्य पदच्छेदः द्रष्टव्यः। षष्ठी इति प्रथमाविभक्तेः एकवचनं भवति। स्थाने योगा इत्यपि प्रथमाविभक्तेः एकवचनं भवति। तत्र वयम् अत्रापि तथैव करिष्यामः, यथा अस्माभिः गतपरिभाषायाः अवगमने कृतं। वयम् आदौ अत्र षष्ठीस्थाने योगा इत्यस्य सूत्रस्य पदविभागं सामान्येन दृष्ट्वा सामान्येन सूत्रार्थं ज्ञात्वा एकस्मिन् उदाहरणे सूत्रार्थस्य संगतिं कृत्वा ततः परं व्याख्यायां प्रवेक्ष्यामः। समीचीनं? कथयति। पदद्वयमपि कस्यां कस्यां विभक्तौ अस्ति इति अस्माभिः दृष्टं। स्थाने योगा इत्यस्य तत्र विभागः द्रष्टव्यः वर्तते। विभागः नाम विग्रहः द्रष्टव्यः वर्तते। कथं विग्रहः कर्तव्यः? समस्तपदम् अस्ति एतत्। अतः स्थाने योगः अस्याः अथवा यस्याः सा स्थाने योगा इत्युच्यते। बहुव्रीहिः समासः अत्र आश्रीयते। स्थाने योगः यस्याः सा स्थाने योगा इति।
अत्र निपातनात् सप्तमी विभक्तिः या अस्ति खलु स्थाने तस्याः अलुक् भवति। विशेषेण अलुक् व्यवस्थां भवन्तः अलुक् समासप्रकरणे एव पठिष्यन्ति, परन्तु अत्र निपातनवशात् नाम सूत्रे एव निपातनवशात् नाम सूत्रे पाठसामर्थ्यात् इति सद्यः सरलतया निपातनशब्दस्य अर्थं जानन्तु। अग्रे वयं सलक्षणं निपातनं नाम किम् इत्यपि पठिष्यामः। निपातः तु भिन्नः। निपातः पूर्वं पठितः, प्राग्रीश्वरान् निपाताः। निपातनम् अपि कश्चन विषयः, तं विषयम् अग्रे पठिष्यामः। भवतु। अतः अत्र किमुच्यते नाम सप्तम्याः अलुक् भवति, सप्तमी न लुप्यते इति तत्र विग्रहः। सूत्रार्थं प्रति आगच्छन्तु। कौमुद्यां सूत्रार्थः कथम् उक्तः? अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या इति। अस्य अहं सरलम् अर्थम् आदौ वदन्नस्मि। भवतां सरलतया बुद्धौ यथा विषयः आरम्भस्तरे प्रविष्टः यथा स्यात्, विशेषस्तु व्याख्यायां द्रक्ष्यते। कथयति अनिर्धारितसम्बन्धविशेषा। अत्र आदौ अस्य पदस्यापि विग्रहं जानन्तु। अनिर्धारितः सम्बन्धविशेषः यस्याः, मूले अपि वक्ष्यति अग्रे, सा अनिर्धारितसम्बन्धविशेषा भवति। अयं सूत्रार्थः च कथं लब्धः इत्यपि अग्रे ज्ञास्यते। सद्यः सूत्रार्थस्य भवन्तः स्पष्टतां कुर्वन्तु सामान्यतया। अनिर्धारितः सम्बन्धविशेषः यस्याः सा अनिर्धारितसम्बन्धविशेषा भवति। का सा? षष्ठी। नाम तादृशी षष्ठी। षष्ठी का अस्ति? षष्ठी विभक्तिः अस्ति, यस्याः सम्बन्धविशेषस्य निर्धारणं नास्ति। नाम अस्याः षष्ठ्याः सम्बन्धः क्व अथवा अर्थः कः, कस्मिन् अर्थे एषा षष्ठी उपयुज्यते। षष्ठी बहुषु अर्थेषु उपयुज्यते। सम्बन्धार्थे उपयुज्यते षष्ठी। तत्र सम्बन्धाः बहवः सन्ति। तान् सम्बन्धान् वयम् अग्रे व्याख्यायां मूले एव स्पष्टीकरिष्यामः। यथा स्वस्वामिभावादिसम्बन्धाः, जन्यजनकभावादिसम्बन्धाः, अवयविभावसम्बन्धाः, प्रकृतिविकृतिभावसम्बन्धाः, एवं रीत्या बहवः सम्बन्धाः वर्तन्ते। तर्हि यस्याः सम्बन्धविशेषः अनिर्धारितः वर्तते, न निर्धारितः वर्तते, नाम एषाः अस्याः षष्ठ्याः अयं सम्बन्धः वर्तते अथवा अयं विशेषः सम्बन्धः अस्याः वर्तते। यथा वयं एकं प्रयोगं शृणुमः। यथा दशरथस्य पुत्रः रामः, एवं खलु? अथवा दशरथस्य पुत्रः इति वयं वदामः यदि, तर्हि तत्र षष्ठी विभक्तिः श्रूयते। कस्मिन् पदे श्रूयते? दशरथस्य इत्यस्मिन् पदे श्रूयते। समीचीनं। तर्हि तत्र तस्याः षष्ठ्याः वयं कमर्थम् अवगच्छामः? आम्, अत्र सम्बन्धार्थः वर्तते। सम्बन्धे अपि कीदृशं सम्बन्धम् अवगच्छामः? आम्, अत्र जन्यजनकभावसम्बन्धः वर्तते। दशरथः तत्र जनकः, पुत्रः तत्र जन्यः। अतः जनकजन्यभावसम्बन्धः अथवा जन्यजनकभावसम्बन्धः तत्र कश्चन भवति। अतः वयं तत्र वदामः अत्र षष्ठी, सम्बन्धषष्ठी वर्तते। सम्बन्धः अपि कीदृशः? जन्यजनकभावसम्बन्धः अत्र वर्तते। अतः तादृशस्थलेषु अस्माभिः स्पष्टतया ज्ञायते, आम्, अत्र षष्ठ्याः कश्चन सम्बन्धनिर्धारणं स्पष्टतया एव ज्ञायते। भावसम्बन्धः अत्र कश्चन वर्तते, प्रसङ्गानुरोधेन तज्ज्ञायते।
तादृशाः सम्बन्धाः जन्यजनकभावादिसम्बन्धाः यत्र षष्ठ्याः श्रवणेन दर्शनेन वा न ज्ञायते निर्धारणमेव वयं कर्तुं न शक्नुमः यत् अत्र अस्याः षष्ठ्याः कः अर्थः यस्याः वस्तुतः षष्ठ्याः सामान्येन सम्बन्धार्थः परन्तु सः सम्बन्धार्थः कथम् अत्र सम्बन्धस्य सङ्गतिः कर्तव्या इति जन्यजनकादिभावानां सम्बन्धानां यत्र स्फुटतया निर्धारणमेव न जायते अतः तादृशी सा षष्ठी अनिर्धारितसम्बन्धविशेषा षष्ठी भवति। समीचीनं। सा षष्ठी स्थाने योगा बोध्या इत्युच्यते। षष्ठी स्थाने योगा इत्युच्यते। नाम तत्र स्थाने इति यत् सप्तम्यन्तं वर्तते इति तत्र स्वयमेव आगत्य युक्तं भवति पदं। यथा इको गुणवृद्धिः यत्र षष्ठ्यन्तेन यत्र गुणः भवतु वृद्धिः भवतु तत्र इकः इति षष्ठ्यन्तं पदम् आगत्य उपतिष्ठते इति खलु उक्तं पूर्वं। तत्र इकः इति षष्ठ्यन्तं पदम् आगत्य तिष्ठति परन्तु इकः इति षष्ठ्याः तत्र अर्थः कः? एवमेव यत्र यत्र षष्ठी श्रूयमाणा वर्तते शास्त्रे तत्र तस्याः षष्ठ्याः अर्थः कः इति चेत् तत्र अर्थावगमनाय षष्ठ्यन्तं यत् पदं वर्तते तेन सह स्थाने इति योजनीयं। तदा अर्थः भवति इकः स्थाने यण् स्यात् अचि। एवं खलु सूत्रमस्ति। इदानीम् उदाहरणं स्वीकुर्मः। एकं सरलम् उदाहरणं प्रसिद्धं च सरलम् उदाहरणं दृष्ट्वा वयं व्याख्यायां प्रवेक्ष्यामः। तत्र किमुच्यते इकः स्थाने इको यणचित्यस्य सूत्रार्थः बहुद्विः दृष्टः स्यात् उदाहरणानि अपि साधितानि स्युः। कथं सूत्रार्थः क्रियते? इकः स्थाने यण् स्यात् कदा अचि परतः नाम अच् यदा परतः भवति परे यदा अच् भवति तदा। उदाहरणं किं? दधि अत्र। दधि इत्यत्र धकारोत्तरवर्ती यः इकारः तस्य इकारस्य स्थाने यण् भवति अतः ई स्थाने य इति भवति। दध् य अत्र मेलनेन दध्यत्र इति उदाहरणं सिद्ध्यति। तर्हि तत्र ई यः वर्णः वर्तते तस्य स्थाने किं? स्थाने तस्य स्थाने अस्माभिः य कृतः। तर्हि सः अर्थः कुतः आगतः इति चेत् इको यणचि इति सूत्रस्य अयम् अर्थः अस्ति अतः सः अर्थः अस्माभिः अत्र अप्लै कृतः नाम तस्य अत्र प्रवृत्तिः प्रवर्तनं कृतं। परन्तु इकः इति षष्ठी खलु श्रूयते तस्याः षष्ठ्याः स्थाने इति अर्थः नाम इकः स्थाने इति एतादृशः अर्थः तया षष्ठ्या कथम् अवगम्यते इति चेत् षष्ठी स्थाने योगा इत्यनया परिभाषया अवगम्यते। तया परिभाषयापि कथम् अवगम्यते नाम स्थाने योगा इति कथम् उच्यते तया परिभाषया अपि इति चेत् कश्चन नियमः कश्चन एतत् शास्त्रीयः कश्चन नियमविशेषः क्रियते एषः नाम षष्ठी स्थाने योगा बोध्या। कीदृशी षष्ठी? अनिर्धारितसम्बन्धविशेषा षष्ठी इति। अत्र इकः यण् अचि इति अस्ति। किं यथा लोके सम्बन्धः दृश्यन्ते जन्यजनकभावः तादृशः यः कोऽपि सम्बन्धः अत्र अस्माभिः निर्धारयितुं शक्यते वा? पश्यन्तु इकः यण् किम् इक् इति जनकः अस्ति वा? यण् तस्य पुत्रः अस्ति वा? सङ्गतिः एव न भवति। यथा दशरथस्य पुत्रः रामः इतिवत्। अथवा अत्र किम् अवयवावयविभावसम्बन्धः वर्तते वा? कश्चन अवयवी तत्र इक् अस्ति यण् तस्य अवयवः वर्तते एतादृशः सम्बन्धः गम्यते वा? न खलु न गम्यते।
किं भावाख्यः कश्चन सम्बन्धः अत्र अस्ति वा? न खलु, तादृशः अपि अत्र सम्बन्धः नास्ति, एवं खलु? अतः लोके ये षष्ठ्यर्थाः उच्यमानाः वर्तन्ते तान् आदाय अत्र वयं अपेक्षितस्य विशिष्टस्य सङ्गतस्य च अर्थस्य निर्धारणं कर्तुं न शक्नुमः। अतः इकः इत्यत्र श्रूयमाणा या षष्ठी, नाम इक इत्यस्य षष्ठीविभक्तेः एकवचने इकः इति भवति, सा षष्ठी अनिर्धारितसम्बन्धविशेषा षष्ठी भवति। तस्याः यः कोऽपि सम्बन्धः तत्र निर्धारयितुं न शक्यते। अतः तादृशी या षष्ठी अत्र शास्त्रे दृश्यमाना वर्तते सा स्थाने योगा बोध्या। नाम तत्र स्थाने इति शब्देन आगत्य योगः क्रियते, नाम तस्य तत्र अस्माभिः स्थाने इति शब्दः तत्र योजनीयः भवति, तस्य योगः कर्तव्यः भवति इत्यर्थः। तेन इकः स्थाने यण् भवति। तत्र स्थानं नाम किम् इत्यपि अग्रे वक्ष्यते, तत्रापि विचारः अस्ति। स्थानं नाम प्रसङ्गः। प्रसङ्गः इत्यनेन किं ग्राह्यं तत्सर्वम् अग्रे आगमिष्यति। मूले वक्ष्यति स्थानं प्रसङ्गः इति, स्थानञ्च प्रसङ्गः इति वक्ष्यति, तत्सर्वम् अग्रे आगमिष्यति। परन्तु सद्यः अत्र भवन्तः एतां स्पष्टतां कुर्वन्तु। नाम इको यणचि इत्यस्य इकः स्थाने, नाम इ इति दधि इत्यत्र यः धकारात् परः इकारः अस्ति, तम् इकारम् अपाकृत्य तस्य स्थाने य आगच्छति इति अर्थः षष्ठीस्थाने योगा इति परिभाषायाः कारणात् लभ्यते। समीचीनम्। इति तु सूत्रस्य सरलः कश्चन अर्थः अस्माभिः अत्र दृष्टः। तस्य अतीव सरलं प्रसिद्धञ्च उदाहरणम् एकम् अस्माभिः दृष्टम्। इदानीं वयं व्याख्यां प्रविशामः। व्याख्यायां ये कृताः वर्तन्ते विशिष्टाः विचाराः, तान् विचारान् इदानीं वयं द्रक्ष्यामः। समीचीनम्। अस्तु, आयान्तु। षष्ठीस्थाने योगा इति उक्त्वा अग्रे कथयति व्याख्याता, स्थानं प्रसङ्गः इति वक्ष्यति, मूले एव वक्ष्यति। नाम स्थानं कः भवति, प्रसङ्गः भवति इति। सः प्रसङ्गः कः, अथवा प्रसङ्गशब्देन अत्र किं ग्राह्यम् इति सर्वम् अग्रे वक्ष्यते, तद् वयम् अग्रे ज्ञास्यामः। सद्यः स्थानं नाम किं, स्थानं नाम प्रसङ्गः, प्रसङ्गः अपि नाम कः इति एतादृशी जिज्ञासा यदि, तत्सर्वम् अस्माभिः विस्तरेण चर्चनीयम् अस्ति। अतः सद्यः स्थानं नाम किं, स्थानं नाम प्रसङ्गः इत्येव बुद्धौ स्थापयन्तु। अग्रे आगच्छन्तु। तस्मिन् वाचकतया योगः यस्याः सा स्थाने योगा। तस्मिन् वाचकतया नाम स्थानम् इति यद् वर्तते, तस्मिन् स्थाने नाम स्थान इति शब्दस्य वाचकतया योगः यस्याः सा स्थाने योगा, नाम या षष्ठी वर्तते सा षष्ठी स्थाने योगा वर्तते। नाम तस्याः षष्ठ्याः श्रवणेन दर्शनेन वा तत्र स्थाने इति यत् पदं वर्तते सप्तम्यन्तं, तद् पदं तत्र वाच्यं भवति। नाम तत्पदं तत्र आगत्य उपस्थितं भवति इति। नाम एतया अस्याः षष्ठ्याः वाचकत्वं वर्तते। नाम एषा षष्ठी कञ्चन शब्दविशेषं कथयति। सः शब्दविशेषः कः, स्थाने इति। तर्हि वाच्यः कः भवति, स्थाने इति भवति। वाचकता कस्याः भवति, षष्ठ्याः भवति। सरलतया इतोपि एतां पङ्क्तिं यदि कथयामि, नाम या षष्ठी वर्तते तया षष्ठ्या
अथवा तेन षष्ठ्यन्तेन सह स्थाने इति आगत्य तिष्ठति इत्यर्थः। किं कथितवान्? तस्मिन् वाचकतया योगः यस्याः सा स्थाने योगा इति बहुव्रीहि समासः अस्ति अत्र। पूर्वं सामान्येन मया विग्रहः उक्तः आसीत्, सामान्यतया यथा अवगमनं स्यात् तदर्थम्। तदेव अग्रे कथयति, निपातनात् सप्तम्याः अलुक्। नाम अत्र निपातनवशात्, नाम अस्मिन् सूत्रे पाठसामर्थ्यादेव सप्तमी विभक्तिः या वर्तते सा विभक्तिः अत्र न लुप्यते, तस्याः लुक् न भवति, तस्याः लोपः न भवति, तस्याः अलुगेव भवति इत्यर्थः। समीचीनम्। अग्रे कथयति, इको यणचि इत्यादौ षष्ठी संबंधार्थिका इत्यर्थः। नाम इको यणचि इत्यादौ या षष्ठी श्रूयते, क्व श्रूयते? इकः इत्यत्र श्रूयते। सा षष्ठी कीदृशी वर्तते? स्थानरूपसम्बन्धार्थिका अस्ति। नाम स्थानरूपसम्बन्धः अर्थः नाम प्रयोजनम् अस्ति यस्याः, अर्थः नाम प्रयोजनम् अस्ति यस्याः सा स्थानरूपसम्बन्धार्थिका वर्तते। नाम स्थाने इति सप्तम्यन्तेन सह तस्याः सम्बन्धः भवति। अतः एव इकः स्थाने इति एतादृशाः तत्र अर्थाः अस्माकं तत्र षष्ठीश्रवणानन्तरम् उपस्थिताः लक्षयिष्यन्ते। समीचीनम्। अग्रे कथयति, लोके तावत् 100 षष्ठ्यर्थाः। भाष्यकारेण तत्र शताधिकाः नाम 100 षष्ठ्याः अर्थाः उक्ताः वर्तन्ते। नाम शताधिकाः तत्र षष्ठ्याः अर्थाः भवन्ति इति। तत्र भाष्यस्य अहम् एकां पङ्क्तिम् अत्र उद्धर्तुम् इच्छामि भवताम् इतोपि स्पष्टतार्थं। तत्र षष्ठीस्थाने योगा इत्यस्य सूत्रस्य अन्ते गत्वा भवन्तः पश्यन्ति, तत्र अन्तिमाः पङ्क्तयः भवन्ति। तत्र भाष्यकारः एवं कथयति। कथं कथयति? यद्यपि बालमनोरमायां सः विषयः न उक्तः वर्तते, परन्तु बालमनोरमायाः पङ्क्तिं स्पष्टीकर्तुम् अहं भाष्यस्य पङ्क्तिम् अत्र भवतां सविधे कथयन्नस्मि। तत्र किमुक्तं? तत्र कस्मिंश्चित् विचारे उच्यते, ननु चोक्तम् 100 षष्ठ्यर्थाः। नाम षष्ठ्याः कति अर्थाः वर्तन्ते? 100 वर्तन्ते, नाम 100 अर्थाः वर्तन्ते, 100। यावन्तः वा सन्ति ते सर्वे षष्ठ्याम् उच्चारितायां प्राप्नुवन्ति इति। नाम 100 यावन्तः षष्ठ्याः अर्थाः वर्तन्ते ते सर्वेपि षष्ठ्याम् उच्चारितायां, नाम षष्ठ्याः यदा उच्चारणं क्रियते तदा ते अर्थाः प्राप्नुवन्ति इति। अग्रे कथयति, नैष दोषः यद्यपि लोके बहवः अभिसम्बन्धाः। नाम षष्ठ्याः बहवः अर्थाः वर्तन्ते। के? नाम सम्बन्धः। षष्ठ्याः अर्थः कः? सम्बन्धः। सम्बन्धार्थाः बहवः सन्ति। कीदृशाः? तत्र अग्रे कथयति, आर्थाः यौनाः मौखाः स्रौवाश्च इति भाष्ये उक्तम्। नाम भाष्ये षष्ठ्याः ये अर्थाः वर्तन्ते ते अर्थाः लोके शताधिकाः, नाम 100 अर्थाः वर्तन्ते। ते च एवं श्रूयन्ते। कथं श्रूयन्ते? तत्र व्याख्याता कथयन्नस्ति। भाष्यस्य पङ्क्तिं यथावत् अत्र आनीय कथयन्नस्ति। किं कथयति पश्यन्तु। व्याख्यातुः बालमनोरमायां पङ्क्तिं पश्यन्तु। यदि च भवतां पुरतः भाष्यमपि अस्ति तर्हि भाष्यमपि उद्घाट्य पश्यन्तु, पूर्णतया स्पष्टता भविष्यति। यदि भाष्यं नास्ति तर्हि शृण्वन्तु अवधानेन। किं कथयति? लोके तावत् 100 षष्ठ्यर्थाः इति व्याख्यातुः पङ्क्तिः नास्ति, भाष्यस्य पङ्क्तिः अस्ति। किं कथयति? आर्थाः यौनाः मौखाः स्रौवाश्च इति।
नाम एवं रीत्या बहवः षष्ठ्याः अर्थाः वर्तन्ते लोके। तत्र आर्थाः केचन अर्थाः षष्ठ्यर्थाः भवन्ति, केचन षष्ठ्यर्थाः यौनाः भवन्ति, केचन षष्ठ्यर्थाः मौखाः भवन्ति, केचन च षष्ठ्यर्थाः स्रौवाः भवन्ति। इदानीं वयम् अत्र किञ्चित् सामान्येन नाम आर्थाः षष्ठ्यर्थाः कीदृशाः भवन्ति, यौनाः अर्थाः कीदृशाः भवन्ति, मौखाश्च अर्थाः कीदृशाः भवन्ति, स्रौवाश्च अर्थाः कीदृशाः भवन्ति इति सामान्येन वयं विचारं कुर्मः। यथा तत्र उच्यते, तत्र अर्थः नाम धनं। धनं पुरस्कृत्य अथवा धनम् आदाय अथवा धनकारणात् उत्पन्नाः ये स्वस्वामित्वादिसम्बन्धाः भवन्ति, ते सम्बन्धाः षष्ठ्याः अर्थाः आर्थाः षष्ठ्यर्थाः उच्यन्ते। अर्थः नाम तत्र धनं। धनकारणेन ये सम्बन्धः नाम षष्ठ्यर्थाः उत्पद्यन्ते, ते अर्थाः ते षष्ठ्याः ते अर्थाः के उच्यन्ते, आर्थाः इत्युच्यन्ते। यथा राज्ञः पुरुषः तत्र स्वस्वामित्वं गम्यते, स्वस्वामित्वमपि तत्र अर्थम् आदाय गम्यते। पुरुषः राज्ञः सविधे आगत्य कार्यं करोति, अतः तत्र कश्चन धनगता तत्र उत्पत्तिः जायते अस्य स्वस्वामित्वभावसम्बन्धस्य। स्वस्वामित्वभावस्य सम्बन्धः कश्चन षष्ठ्याः अर्थः वर्तते। अतः एवं रीत्या आर्थाः षष्ठ्यर्थाः तत्र लोके श्रूयन्ते इति एकः प्रकारः। एवमेव द्वितीयः प्रकारः कः उक्तः तत्र भाष्ये, यश्च अत्र व्याख्यात्रा उच्यमानः वर्तते, यौनाः अपि तत्र षष्ठ्यर्थाः भवन्ति। नाम योनेः उत्पन्नाः ये सम्बन्धाः भवन्ति ते षष्ठ्यर्थाः भवन्ति। यथा पितृत्वादि, जनकस्य पुत्रः रामः, एते सर्वेपि सम्बन्धाः षष्ठ्यर्थाः ये सन्ति ते षष्ठ्यर्थाः यौनाः भवन्ति। योनिगतसम्बन्धत्वेन लब्धाः षष्ठ्यर्थाः एते यौनाः अर्थाः भवन्ति इति उच्यते। अग्रे किमुक्तं, मौखाः अपि केचन षष्ठ्यर्थाः भवन्ति। एतत् सर्वं किमर्थं बोध्यमानम् अस्ति अथवा उच्यमानम् अस्ति, व्याख्यात्रा यद्भवन्तः अग्रे गत्वा षष्ठीस्थाने योगा इत्यस्य यः सूत्रार्थः कृतः, अनिर्धारितसम्बन्धविशेषा षष्ठी, तस्य सम्यक्तया अर्थं यथा भवन्तः ज्ञातुं शक्नुयुः तदर्थमिदम्। तर्हि मौखाः केचन सम्बन्धाः भवन्ति। यथा मुखगतक्रिया यत्र जायमाना भवति, यथा अध्यापनकर्मणा उत्पन्नः यत्र भवति गुरुशिष्यभावः। तत्र गुरुः पाठयति, शिष्यः शृणोति। अतः तत्र गुरुः मुखात् किमपि वचनं वदति, तत् श्रुत्वा शिष्यः सम्यक्तया अन्तःकरणे बुद्धौ वा अवधारयति। अतः मुखं तत्र प्रधानकारणं भवति गुरुशिष्ययोः सम्बन्धस्थापनाय। अतः तादृशाः अर्थाः षष्ठ्यर्थाः यत्र गुरुशिष्ययोः मध्ये कश्चन सम्बन्धम् उपस्थापयन्ति ते अर्थाः मौखाः अर्थाः भवन्ति इत्युच्यते। एवमेव अग्रे चतुर्थः अर्थः उक्तः, नाम शतविधेषु षष्ठ्यर्थेषु एते प्रधानाः अर्थाः भवन्ति। एतेषु एव ते शतम् अर्थाः अन्तः अवान्तरार्थत्वेन विभक्ताः भवन्ति। किमुच्यते, स्रौवाः इति उच्यते। स्रौवाः नाम तत्र स्रुवा कश्चन भवति, नाम तत्र वेदे तत्र यज्ञादौ स्रुवादीनां वस्तूनां
तत्र उपयोगः क्रियते खलु। साधनीभूताः भवन्ति सुर्वादयः, येन आहुतिदानं क्रियते, यस्मिन् घृतं प्रपूर्य आहुतिः दीयते। अतः तत्र यज्ञादिद्वारा उत्पन्नः यः ऋत्विकादिसम्बन्धः, ऋत्विक्त्वादिसम्बन्धः यः भवति, तत्र यजमानः भवति, कश्चन ऋत्विग् भवति, तयोः मध्ये तत्र यः सम्बन्धः उपस्थाप्यते, नाम सः सम्बन्धः सुर्वादिभिः उपकरणैः अथवा साधनीभूतैः वस्तुभिः यः सम्बन्धः उपस्थाप्यते, सः सम्बन्धः स्रौवः सम्बन्धः इत्युच्यते। अतः एतादृशाः स्रौवाः सम्बन्धाः अपि तत्र श्रूयन्ते इति भवन्तः एतं विषयम् इतोपि आधिक्येन स्पष्टीकर्तुं शक्नुवन्ति यदि षष्ठीस्थाने योगा इत्यत्रत्यं भाष्यं पश्यन्ति। महाभाष्यं तु तादृशः ग्रन्थः वर्तते व्याकरणस्य, अस्मिन् जगति तादृशी विद्या न स्यात्। 14 विद्यास्थानानि उच्यन्ते, यस्याः विद्यायाः ज्ञानं महाभाष्यग्रन्थात् न भवितुमर्हति। अर्थात् सर्वासामपि ग्रन्थानां तत्र वस्तुतः कथयामः समासेन, नाम संक्षेपेण यदि क्वचित् सर्वासामपि विद्यानां ज्ञानं प्राप्तव्यं तर्हि व्याकरणमहाभाष्यं जीवने अवश्यं पठनीयम्। अतः एव उच्यते महाभाष्यं वा पालनीयं, महाराज्यं वा पालनीयं, महाभाष्यं वा पठनीयम् इति। नाम तथा तत्र विद्यानां समाहारः भवति। अस्तु, एवञ्च एतावता अस्माभिः अस्मिन् सूत्रे लोके ये 100 उक्ताः वर्तन्ते ते कथं भिद्यन्ते, नाम आर्थाः यौनाः, मौखाः, स्रौवाश्च भवन्ति इति एतावान् विषयः एतावत्पर्यन्तं ज्ञातः वर्तते। अस्य प्रयोजनं तु अग्रे वर्तते, अग्रे करिष्यमाणेन विचारेण सह अस्य प्रयोजनं वर्तते। अतः इतः अग्रिमं पाठं वयं षष्ठीस्थाने योगा इति सूत्रस्य अग्रे पठिष्यामः, अग्रिमे पाठे पठिष्यामः। अद्य तु तावत् एतावानेव विषयः अत्र उपसंह्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अत्र एषः षष्ठः पाठः अपि सम्पन्नः भवति।